ओम. संस्कृत मुद्गल पुराण खंड 9 योगचरितम अध्याय 3 गणेश स्वरूप वर्णनम. श्री गणेशाय नमः. मुद्गल उवाच. अधुना शृणु दक्षत्वं पूर्णशान्तिप्रदायकं चरितं गणनाथस्य यत् अयोगे मायया हीनः सदा बन्धविवर्जितः निमग्नस्य ब्रह्मसुखे तिष्ठ नित्यं विशेषतः स्वानन्दाख्यं परं ब्रह्म नष्टं गणेशयोगतः पुनः सृष्टं गणेशेन पूर्णयोगस्वरूपिणा एवं पुनः प्रनष्टं तत् कालेन बहुना विधे पुनः सृष्टं पुनर्नष्टं कल्पा एवं गता बहु नित्यं त्वयोगसंस्थः स गणेशो ब्रह्मनायकः विचारमकरोच्चित्ते दृष्ट्वा स्वानन्दजं भ्रमम् अहो मायाप्रभावेण ब्रह्मस्वानन्दधारकं नानाभावयुतं भूत्वा पुनर्भवति नश्यति मायाविहीनभावेनाहं सदा मोहवर्जितः अखण्डयोगसंयुक्तोत्तिष्ठं ब्रह्मपरायणः अविनाशिपदं दत्तं मह्यं केन महात्मना न ब्रह्मनाशसंयुक्तमविनाशि न विद्यते. दक्ष उवाच. अविनाशी समाख्यातं देहिरूपं पुरा त्वया स्वत् उत्थानकेनैव सृष्टं तदेव निश्चितं स्वसंवेद्यात् परं ब्रह्मा योगरूपं प्रकीर्तितं तदेव केन योगीश विनाशी कथ्यते त्वया. मुद्गल उवाच. नाशानाशादिभेदांश स्वानन्दात् सम्भवन्ति च भेदाभेदादिहीनं तत् स्वसंवेद्यं प्रकीर्तितं शिष्यस्य बोधदानार्थं योगिनस्तं वदन्ति च कथितुं नैव शक्यत्वात् किञ्चित् भेदं प्रजापते अयोगम विनाशाख्यं कथयाम्यधुना परं नाशरूपं स्वसंवेद्यं बोधार्थं नात्र संशयः अयोग्यश्चिन्तया विष्टो बभूवे बन्धहीनतः निवृत्तिजं सुखं तुच्छं मानयामास चेतसा सदा मायाविहीनत्वं ममास्तत्र न संशयः मायायुक्तविहीनत्वं नैव ब्रह्मणि विद्यते विचार्य खेदसंयुक्तो योगमार्गपरोऽभवत् अयोगो हृदि संचित्य तपस्ततापदारुणं दशवर्षैर्गणाध्यक्षः प्रसन्नो हृदि संस्थितः दर्शयामास मन्त्रं स एकाक्षरं स्वकीयकं दृष्ट्वा योगो जजापाति हर्षितो मन्त्रमुत्तमं ध्यात्वा मन्त्रस्वस्वरूपस्त्वं गणेशं शान्तिदायकम् ततः स्वल्पेन कालेन रूपं गणपतेः शुभं ददर्श गजवक्त्रादि चिह्नयुक्तं महाप्रभुः ततोऽति विस्मितो भूत्वा विचारमकरोत् हृदि कोऽयं गजाननो देवः स्त्रीभ्यां संशोभते हृदि गणेशकृपया ज्ञानं बभूव तस्य शाश्वतां तेन सर्वं योगेन ज्ञातं विघ्नेश चेष्टितं ततो हर्षितो भूत्वा ध्यात्वा देवं गजाननं मन्त्रं जजापयोगज्ञः शान्तिप्राप्त्यर्थमादरात् स्वयं स्वल्पेन कालेन पूरो ययो गजाननः वरदो भक्तवात्सल्यान् महाभक्तस्य भोविधे. दक्ष उवाच. आश्चर्यं विप्रवदसि ज्ञायते न मया परं रहस्यं तेद्यवाक्यस्य योगग्रन्थिकस्य च अष्टो विनायकाः प्रोक्ता
तास्ते सर्वे गजवक्त्रिणः एकदन्तादिश्चिह्नैश्च संयुक्ता गणपाः किल संयोगस्थं गणेशानं भजन्ते नन्यमानसाः तेषां हृदि गणेशानः प्रकटो जायते यदा तदा ते विस्मिता भूत्वा न जानन्ति स्वरूपकं नित्यं गजाननः प्राज्ञा गजाननं कथं मुने एकाक्षररहस्यं ते न जानन्ति कथं प्रभो एकाक्षरस्य भावेन संस्थिता नित्यमञ्जसा तथा संयोगरूपस्थो गणेशो गणनायकं मंत्रयुक्तं न जानाति मंत्राकृतिधरा कथम् अयोगगणनाथोऽयं गजाननाकृतिं धरन् सम्मन्त्रो मंत्रयुक्तं तं न जानाति गणेश्वरं कीदृशो गणनाथस्तु पूर्णयोगप्रवाचकः यं न जानन्ति विघ्नेशास्तदा कृतिधरा अपि संयोगे गणनाथोऽपि सिद्धिबुद्धिसमन्वितः अयोगे सिद्धिबुद्धिभ्यां हीन एव स वर्ण्यते पूर्णयोगे गणेशानः संयोगायोगवर्जितः मायाभ्यां संयुतः प्रोक्तः कथं वद रहस्यकम् मुद्गल उवाच सम्यक् पृष्ठं त्वया दक्ष रहस्यं परमाद्भुतं योगिनां सुखदं पूर्णं शान्तिदं भावितात्मनाम् एकाग्र चित्तभावेन शृणु तस्य चरित्रकम् अन्यथा भ्रान्तिसंयुक्तो भविष्यसि निरन्तरं यथा विश्वमिदं नित्यं ब्रह्माकारं प्रवर्तते तथापि ब्रह्मरूपं तन्न जानाति हृदि स्थितं नामरूपविहीनस्त्वान् मन्त्रस्तस्य न विद्यते तपसा युक्तभावेन प्रणवं पश्यति प्रभुं सर्वाकारं महाबीजं प्रणवाकृतिरूपिणं दृष्ट्वा विस्मयभावेन विचारमकरोत् हृदि तपसा योगभावेन चतुष्पादं जगन्मयं जानाति कृपया तस्य मन्त्रराजं जगद्यथा ततो योगप्रभावेण प्रणवार्थस्वरूपिणं देवं सर्वात्मभावस्थं पश्यति विश्वमञ्जसा दृष्ट्वाति विस्मितं भूत्वा विचारयति चेतसि तपसा योगभावेन तं जानाति महाप्रभुं ततो योगप्रभावेण शान्तिस्थं गणनायकं पश्यति वक्रतुण्डांश्च ब्रह्म स्वानन्दगं परं प्रणवो देहरूपश्चेत् प्रणवार्थो गजाकृतिः शिरस्तयोश्च संयोगे गणेशो योगरूपधृक् योगाकारं महाद्रूपं दृष्ट्वा विस्मितमानसं विश्वं भक्तिसमायुक्तं भजनार्थं मनोदधे एतादृशं सुशान्तिस्थं ब्रह्मदेहधरं कथं भवति तस्य सेवा वै कुर्वे नित्यं महात्मनः हृदि स्थितं तस्य भावं ज्ञात्वा रूपधरः प्रभु गजाननो बभूवापि पुनर्दृष्ट्वातिविस्मितं तं पश्यति प्रजानाथ कोऽयं भिन्नस्वरूपधृक् ततस्तं तस्य जानाति कृपया योगसेवया गणेशानं मूर्तिधरं भजतेन्नन्यभावतः मन्त्रादीना रहस्येन जानीहि विश्वमादरात् तथा गणेश्वरः प्रोक्ता अष्टौ योगप्रवाचकाः तेषां हृदि स्थितं ब्रह्म स संवेद्यं न संशयः महेश्वर्यं प्रसंयुक्ता न जानन्ति कदाचन वयं ब्रह्मस्वरूपाश्च प्रत्येकं मानयान्ति ते न मत्तः परमं किञ्चित् ज्ञात्वा मोहसमन्विताः विश्वात्मनि च विश्वस्मिन् क्रीडायुक्ता बभूविरे कृत्वा नानाविधं खेलं नानाकल्पपरायणाः एवं बहो गते काले शान्तिमिच्छन्ति शाश्वतीं ततः क्रीडां विहायैव स्वमहिम्ना
भवन् स्थिताः। तथापि ते पुनर्विश्वप्रवशाः ससृजुः स्वयं। ततस्ते खेदसंयुक्ता विचारं कुर्वते परं। केन स्मं प्रेरिता विश्वं सृजामो विविधं वयम्। अतः स्वाधीनता नो न विद्यतेऽपि कदाचन। वयं न ब्रह्मरूपांश मायामोहयुताः सदा। एवं मनसि सन्धार्यं समाधिदं तपसा योगसंयुक्ता बभूवुर्नात्र संशयः। क्रमेण गणपा सर्वे पूर्णयोगस्वरूपिणी। लयं ययुः सुशान्तिस्था शान्तरूपे प्रजापते। तत्र विधिं प्रवक्ष्यामि शृणु संशयनाशकं। योगाष्टदा समाख्यातस्तत् स्वरूपं सुयोगदकं। शमोदम आसनं च प्राणायामश्चतुर्थकः। प्रत्याहारो धारणा वै ध्यानं समाधिरष्टमः। स्वधर्मयुक्तभावेन मनो नियम्य यत्नतः यतते ब्रह्म प्राप्त्यर्थं स शमः परिकीर्तितः। स्वधर्मस्थितिमास्थाय नियमाधिस्वभावतः। दामेद्देहं सुशान्त्यर्थं दमस्तेन प्रकथ्यते। स्वस्तिकादीनि भो दक्ष आसनानि विशेषतः साधयित्वा समतिष्ठेद्योगार्थं मासनं स्मृतं। प्राणायाम ततोऽभ्यस्य लघ्वादिकं क्रमेण च। योगार्थं साधयेद्वायुं स प्राणायाम उच्यते। नानाविषयभोगार्थं गच्छन्तीन्द्रियकाणि तु तेभ्यस्तानि समागुह्य योगयुक्तानि कारयेत्। समनांसि सुशान्त्यर्थं धृत्वा पुनः पुनः इन्द्रियाणि नरः कुर्यात् प्रत्याहारः स वै स्मृतः। महावाक्यादिभिः प्रोक्तं ब्रह्मशब्दार्थभावतः सन्धार्य श्रमेध्यक्ष धारणा सा प्रकृतिता। हृदि ब्रह्मावबोधश्च जायते ऐक्यभावतः। स्वस्य तेन समाख्यातं ध्यानं ब्रह्मसुखप्रदं। ततो ब्रह्मणि सोऽप्येवं लीनः संजायते परे। न ब्रह्म न स्वयं तत्र समाधिः परिकीर्तितः। इदं योगाष्टकं प्रोक्तं योगप्राप्त्यर्थमादरात्। सेविनां ब्रह्मदं पूर्णं भविष्यति न संशयः। तत्र मायायुता जीवा भिन्नदेहधरा मताः। तेषामष्टकमेवं तद्वर्तते साधनात्मकं। ब्रह्माकाराणि प्रोक्तानि तत्त्वानि विविधानि तु। विश्वरूपाणि सर्वाणि ब्रह्माण्यन्यमुखानि च। तेषां योगः समाख्यातस्त्रिविधो नात्र संशयः। देहादिभावशून्यत्वात् तच्छृणुष्व सुखप्रदं। धारणाध्यानके दक्ष समाधिपरिकीर्तितः। त्रिभिर्योगं समाराध्यं शान्तिगानि भवन्ति तु। स्वस्वब्रह्मणि ये सन्ति भोगा ब्रह्मसुखात्मकः। तान् त्यक्त्वा धारयेद्ब्रह्म तपस्तदेव कथ्यते। पूर्णशान्त्यर्थमन्त्यन्तं ब्रह्माणि सम्भवन्ति चेत् त्यक्त्वा भोगांस्त्यक्त्वा
तपस्तेषां ज्ञातव्यं विबुधैः परं मनोवाणिविहीनं न मनोवाणिमयं न च ब्रह्म वेदेषु विख्यातं तदेव गणनायकः न तत्र सगुणं दक्ष निर्गुणं नैव वर्तते गणेशे पश्य वेदेषु योगरूपस्ततः स्मृतः ब्रह्माणि खेदयुक्तानि पराधीनतया यदा तपश्चेरुस्तदा तानि विचार्यं ब्रह्म प्राप्तये अतितपोबलेनैव हृदि स्फीतिः प्रजायते योगस्य मन्त्रराजं तं जानीहि ब्रह्मणां विदे ततो हर्षयुक्तान्ये वानुभवं समस्तरुस्तदा जपस्तदेवं तेषां वै ब्रह्मणां भवति प्रभो हृदि संस्थं ततो योगं ददृशुस्तानि सर्वदा तदेव गणराजस्य रूपं तत्र प्रकीर्तितं ततस्तल्लीनभावेन तिष्ठन्ति ब्रह्मकानि वै गणेशस्य कृपा ज्ञेया तत्र सा कथ्यते बुधैः योग एतादृशं ब्रह्म यदि देहयुतं भवेत् तदा तं प्रभजिष्यामो नित्यमिच्छन्ति तानि तु ब्रह्मदेहधरा सोऽपि बभूव भक्तिमोहितः आययौ वरदानार्थं तेषामग्ने गजाननः ब्रह्मकाराणि चिह्नानि कथितानि पुरा मया गणेशस्य स्वरूपे तु तान्यपश्यंश्च तादृशं ततस्तानि प्रणेमुस्तं पुपुजुस्तं च नित्यशः अन्ते योगमयान्येव बभूवुर्नात्र संशयः एतत्सर्वं समाख्यातं ब्रह्मणां चरितं मया तपोयोगादिकाचारमन्य शृणु प्रजापते वक्रतुण्डो गणेशानो यदि खेदसमन्वितः पराधीनतया दक्ष शान्तियोगपरोऽभवत् तदा तपोयुतः सोऽपि त्रेधा योगार्थमादरात् श्राम्येतेन हृदिस्थं तं लोकयेदेकदन्तकं देहेषु ब्रह्मभावेन वक्रतुण्डः स्थितोऽभवत् तस्माद्देहि स्थितः श्रेष्ठो भिन्नाकारः प्रकीर्तितः अतोऽयं वक्रतुण्डस्तं गजाननं परात्परम् एकदन्तं न जानाति तत्र भेदं वदाम्यहं त्रिगुणाकारदेहश्च तुरीयं मस्तकं मतं वक्रतुण्डस्तयोर्योगे बिन्दुब्रह्मप्रवाचकः चतुर्विधेषु देहेषु मोहयुक्तं च यत् स्मृतं सदा भेदविहीनं तज्जीवसंज्ञं प्रकथ्यते मोहहीनं सदा साक्षिरूपं परात्मधारकम् एकदन्तस्तयोर्योगे सोऽहं मात्रात्मकः स्मृतः जीवो देहरूपस्ततः परमात्मा शिरः स्मृतम् गजाकारं न सन्देहो एकदन्तस्य नित्यदा जीवात्मा परमात्मानौ दृष्ट्वा भेदविवर्जितौ विस्मितः स भवेत् तत्र वक्रतुण्डो गजाननः नानाभेदसमायुक्तो वक्रतुण्डो मयोदितं भेदहीनमेकदन्तं दृष्ट्वा प्रपश्यतं पुनः हृदिस्थं सोऽहमादौ यद्ब्रह्माकारं प्रकथ्यते बिन्दोस्तदेकं
दं बिन्दोस्तदेकदन्ताख्यं न देहाधियुतं कदा सेवार्थं वक्रतुण्डेन प्रार्थितं हृदि संगतं ब्रह्म तदेव भो दक्ष एकदन्तो बभूवः यथा जगदिदं सर्वं ब्रह्माकारं प्रकीर्तितं तथा ज्ञेयं वक्रतुण्डोऽपि एकदन्तस्वरूपधृक् सगुणं नरसंज्ञस्थं निर्गुणं गजवाचकं तयोर्योगे परं ब्रह्म गजाननः प्रकथ्यते सेवार्थं प्रार्थितं सर्वैस्तदेव देहवान्भूत् गणेशो ब्रह्मरूपाख्यो नानाब्रह्मसु संस्थितः अतो गणेश्वरं दक्ष न जानाति गणेश्वरः नानामोहसमायुक्तो भ्रान्तिभावात् सुशान्तिदं स्वत उत्थानभावे तु देहो बिन्दुमयः स्मृतः सोऽहं शिरो राजाकारं तयोर्योगे महोदरः एवं नानाविभिदैश्च नानाब्रह्मपरायणः गणेश्वरः स्थितस्तेषु गजाननादिश्चिन्नितः संयोगे गणनाथस्य स्वत उत्थानकं वपुः उत्थानं परतस्तस्य मस्तकं नात्र संशयः अयोगे बुद्धहीनं तु मस्तकं सिद्धिवर्जितं वपुस्तयोर्न संयोगे गणेशः परिकीर्तितः पूर्णयोगे शरीरं तु मतः संयोगवाचकम् अयोगवाचकं तस्य मस्तके तु अयोगवाचकं तस्य मस्तकं तु गजाकृति अविनाशार्थसंयुक्तो गजशब्दः प्रकीर्तितः अयोगान्न परं ब्रह्मविनाशाख्यं प्रकथ्यते संयोगायोगभावाख्यां भ्रान्तिः सर्वत्र पाठ्यते निराधार चित्ताग दक्षसा सिद्धिः प्रकीर्तिता संयोगायोगभावस्था बुद्धिर्भ्रान्तिधरा मता तयोः स्वामी गणाध्यक्षः पूर्णयोगप्रवाचकः अहं गणेशरूपश्चेत् संयोगायोगकौ मम कुतो माया प्रभावाख्यौ तेन शान्ति लभेन्द्रः सर्वत्राभेदभावेन संयोगात्मा गजाननः तिष्ठस्तत्र न संदेहो युतः संयोगमायया सर्वत्राभेदहीनश्च योगरूपो गजाननः अयोगमायया युक्तस्तिष्ठति व्यतिरेकतः यदि सर्वात्मकं योगं वदामि गणनायकं नानाब्रह्मसु संस्थं तमन्वयाख्यं तदा विदुः नागतं न गतं योगं कदाचित् चेद् चेद् गजाननं नानाब्रह्मसु मुक्तं तं ब्रह्मरेकात्मकं जगुः अतिश्चित्तल ये नैवाहं गणेशो न संशयः
चित्तपञ्चकं स्तृद्य पूर्णयोगमवाप्नुयात्। तत्र समाधिजं सौख्यं वदामि युक्तिभावतः। गणेशेऽहं तदाकारो भवामि यदि योगतः। तदा संयोगजः प्रोक्तोऽनुभवो योगिनां हृदि। यदाहं गणनाथश्च चिन्नागतो न गतः कदा। तदा योगशः प्रोक्तोऽनुभवः शान्तिदायकः। अतो योगमयो योगः कथं तत्र प्रवर्तते। चित्तं नानाविधं दक्ष संयोगायोगधारकं। योगे योगात्मकोऽहं च तदा शान्तिः प्रलभ्यते। शान्तीनां शान्तिरूपा सा योगशान्ति। योगे योगात्मकोऽहं च तदा शान्ति प्रलभ्यते। शान्तीनां शान्तिरूपा सा योगशान्ति प्रजापते। तस्मात् परं विद्यते न ब्रह्मयोगात् सुनिश्चितम्। अतोऽयं गणनाथस्तु ब्रह्मणस्पतिरुच्यते। संयोगायोगकादीनां ब्रह्मणां पातृभावतः। एतत् सर्वं समाख्यातं रहस्यं परमाद्भुतं। गजाननस्य ते दक्ष प्रकृतं शृणु साम्प्रतम्। ओमिति श्रीमदान्ते पुराणोपनिषदि श्रीमन्मौद्गले महापुराणे नवमे खण्डे योगचरित्रे गणेशस्वरूपवर्णनं नाम तृतीयोऽध्यायः।